कदम्बवनचारिणीं मुनिकदम्बकादम्बिनीं नितम्बजितभूधरा सुरनितम्बिनी सेविता नवम्बुरुहलोचनां भिनवाम्बुदश्यामला त्रिलोचनकुटुम्बिनीं त्रिपुरसुन्दरीमाश्रये कदम्बवनवासिनीं कनकवल्लकीधारिणीं महार्हमणिहारिणीं मुखसमुल्लसद्वारुणीं दयाविभवकारिणी विशदलोचनी चारिणी त्रिलोचनकुटुम्बिनी त्रिपुरसुन्दरीमाश्रये कदम्बवनशालया कुचभरोल्लसन्मालया कुचोपमितशैलया गुरुकृपालसद्वेलया मदारुणकपोलया मधुरगीतवाचालया कयापि घननीलया कवचिता वयं लीलया कदम्बवनमध्यगां कनकमण्डलोपस्थिता षडम्बरुहवासिनीं सततसिद्धसौदामिनीं विडम्बितजपारुचिं विकचचन्द्रचूडामणिं त्रिलोचनकुटुम्बिनीं त्रिपुरसुन्दरीमाश्रये कुचाञ्चितविपञ्चिकां कुटिलकुन्तलालङ्कृता कुशेशयनिवासिनीं कुटिलचित्तविद्वेषिणीं मदारुणविलोचनां मनसि जारिसम्मोहिनीं मतङ्गमुनिकन्यकां मधुरभाषिणीमाश्रये स्मरेत् प्रथमपुष्पणीं रुधिरबिन्दुनीलाम्बरा गृहीतमधुपत्रिकां मधुविघूर्णनेत्राञ्चलां घनस्तनभरोन्नतां गलितचूलिकां श्यामलां त्रिलोचनकुटुम्बिनीं त्रिपुरसुन्दरीमाश्रये सकुङ्कुमविलेपनां लकचुम्बिकस्तूरिकां समन्दहसितेक्षणां सशरचापपाशाङ्कुशाम् अशेष जनमोहिनी मरुणमाल्यभूषाम्बरा जपाकुसुमभासुरां जपविधौ स्मराम्यम्बिकां पुरन्दर पुरन्ध्रिकां चिकुरबन्धसैरन्ध्रिकां पितामह पतिव्रतां पटुपटीरचर्चारतां मुकुन्दरमणिं मणि लसदलङ्क्रियाकारिणीं भजामि भुवनाम्बिकां सुरवधूटिका चेटिकाम् इति श्री
त्रिपुरसुन्दरी स्तोत्रं सम्पूर्णम्।